गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद् भागवत षष्ठ स्कंध अथ अष्टादशो अध्यायः। श्रीशुक उवाच। प्रश्नेस्तु पत्नी सवितुः सावित्रीं व्याहृतिं त्रयीम् अग्निहोत्रं पशुं सोमं चातुर्मास्यं महामखान् सिद्धिर्भगस्य भार्याङ्ग महिमानं विभुं प्रभुम् आशिषं च वरारोहां कन्यां प्रासूत सुव्रतां धातुः कुहुसिनी वाली राका चानुमतिस्तथा सायं दर्शमथ प्रातः पूर्णमासमनुक्रमात् अग्नीन् पुरिष्यानाधत्त क्रियायां समनन्तर चर्षणि वरुणस्यासीदस्यां जातो भृगुः पुनः वाल्मीकिश्च महायोगी वाल्मीकाद्भवत् किल अगस्त्यश्च वसिष्ठश्च मित्रावरुणयोर्ऋषि रेतः शिशिचतुः कुम्भे उर्वश्याः सन्निधौ द्रुतं रेवत्यां मित्र उत्सर्गम् अरिष्टं पिप्पलं व्यधात् पौलोम्यामिन्द्र आधत्त त्रीन् पुत्रानितिः नः श्रुतं जयन्तमृषभं तात तृतीयं मीढुषं प्रभुः उरुक्रमस्य देवस्य मायावामनरूपिणः कीर्तौ पत्न्या बृहच्छ्लोकस्तस्यासन् सौभगादयः तत्कर्मगुणवीर्याणि काश्यपस्य महात्मनः पश्चाद्वक्ष्यामहेदित्यां यथा वावततारहा अस्य कश्यपदायादान् दैतेयान् कीर्तयामि ते यत्र भागवतः श्रीमान् प्रहरादो बलिरेव च द्वितीयदावेव दायादौ दैत्यदानववन्दितौ हिरण्यकशिपुर्नाम हिरण्याक्षश्च कीर्तितौ हिरण्यकशिपुर्भार्या कयाधुर्नाम दानवी जम्बस्य तनया दत्ता शुशुवे चतुरः सुतान् संघ्रादं प्रागनुग्रादं ह्रादं प्रह्रादमेव च तत्स्वशा सिंहिका नाम राहुं विप्रचितो गृहीत शिरोहरद्यस्य हरिश्चक्रेण पिबतोऽमृतं संघ्रादस्य कृतिर्भार्या सूतपञ्चजनं ततः ह्रादस्य धर्मनिर्भार्या सूतवातापि मिर्बलं योगस्त्यायत्वतिथये पेचे वातापि मिर्विलः अनुह्रादस्य सूर्म्यायां बाष्कलो महिषस्तथा विरोचनस्तु प्रह्लादिर्देव्यास्तस्याभवद्बलिः बाणज्येष्ठं पुत्रशतं सनायां ततोऽभवत् असनायां ततोऽभवत् तस्यानुभावः शुश्लोक्यः पश्चादेवाभिधास्यते बाण आराध्य गिरिशं लेभे तद्गणमुख्यतां यत् पार्श्वे भगवानास्ते यद्यापि पुरपालकः मरुतश्च दितेः पुत्राश्चत्वारिंशन्नवाधिकाः त आसन् प्रजाः सर्वे नीता इन्द्रेण सात्मताम्। श्रीराजोवाच। कथं ता आसुरं भावं पौह्योत्पत्तिकं गुरो इन्द्रेण प्रापिताः सात्म्यं किं तत् साधु कृतं हि तैः इमे श्रद्धते बृहन्
इमे श्रद्धते ब्रह्मन् ऋषयो हि मया सह परिज्ञानाय भगवंश तन्नो व्याख्यातुमर्हसि। सूत उवाच तद्विष्णुरातस्य सवादरायणि वचो निशम्यादृतमल्पमर्थवत् सभाजयन् सन्निभृतेन चेतसा जगाद सत्रायण सर्वदर्शनः। श्रीशुकुवाच हतपुत्रादितिः शक्र पार्ष्णग्राहेण विष्णुना मन्युना शोकदीप्तेन ज्वलन्ती पर्यचिन्तयत् कदा नु भ्रातृहन्तारम् इन्द्रियाराममुल्बणम् अक्लिन्नहृदयं पापं घातयित्वा शये सुखं क्रमिविड्भस्मसंज्ञासीद्यस्य साभिहितस्य च भूतधृक् तत्कृते स्वार्थं किं वेद निरयो यतः आशासानस्य तस्येदं ध्रुवमुन्नद्धचेतसः मदशोषक इन्द्रस्य भूयाद्येन सुतो हि मे इति भावेन सा भर्तुर् आचचारास्कृत्प्रियं शुश्रूयानुरागेण प्रश्रयेण दमेन च भक्त्या परमया राजन् मनोज्ञैर्वल्गुभाषितैः मनोजग्राह्य भावज्ञा सुस्मितापाङ्गवीक्षणैः एवं स्त्रिया जडी भूतो विद्वानपि विदग्धया बाढमित्याह विवशो न तच्चित्रं हि योषिति भूतान्यादौ प्रजापतिः स्त्रियं चक्रे स्वदेहार्धं यया पुंसां मतिर्हृता एवं शुश्रूषितस्तात् भगवान् कश्यपः स्त्रिया प्रहस्य परं प्रीतो दितिमाहाभिनन्द्य च। श्री कश्यप उवाच वरं वरय वामोरु प्रीतस्तेऽहं निन्दिते स्त्रिया भर्तरि सुप्रीते कः काम इह चागमः पतिरेव हि नारीणां दैवतं परमं स्मृतं मानसः सर्वभूतानां वासुदेवः श्रियः पतिः स एव देवतालिङ्गैर्नामरूपविकल्पितैः युज्यते भगवान् पुंभिः स्त्रीभिश्च पतिरूपधृक् तस्मात् पतिव्रता नार्यः श्रेयस्कामाः सुमध्यमे यजन्ते अनन्यभावेन पतिमात्मानमीश्वरं सोऽहं त्वयार्चितो भद्रे ईदृग्भावेन भक्तितः तत्ते सम्पादये कामं सतीनां सुदुर्लभम्। श्री दितिरुवाच वरदो यदि मे ब्रह्मन् पुत्रमिन्द्रहरणं वृणे अमृत्युमृतपुत्राहं येन मे घातितौ श्रुतौ निशम्य तद्वचो विप्रो विमनाः पर्यतप्यत अहो अधर्मः सुमहानद्य मे समुपस्थितः अहो अद्येन्द्रियारामो योषिन्मय्येह मायया गृहीतचेताः कृपणः पतिष्ये नरके ध्रुवं कोटिक्रमोऽनुवर्तन्त्याः स्वभावमिह योषितः धिङ्मां वतावुधं स्वार्थे यदहं त्वजितेन्द्रियः शरत्पद्मोत्सवं वक्त्रं वचश्च श्रवणामृतं हृदयं क्षुरधाराभं स्त्रीणां को वेद चेष्टितं न हि कश्चित् प्रियः स्त्रीणाम् अंजसा स्वशिषात्मनां
पतिं पुत्रं भ्रातरं वा ग्रन्थ्यर्थे घातयन्ति च प्रतिश्रुतं ददामीति वचस्तन्नमृषा भवेत् वधं नार्हति चेन्द्रोऽपि तत्रेदमुपकल्पते इति संचिन्त्य भगवान् मारीचः कुरुनन्दन उवाच किञ्चित् कुपित आत्मानं च विगर्हयन्। श्री कश्यप उवाच पुत्रस्ते भविता भद्रे इन्द्रहादेव बान्धवः संवत्सरं व्रतमिदं यद्यञ्जो धारयिष्यसि। श्री दितिरुवाच धारयिष्ये व्रतं ब्रह्मन् ब्रूहि कार्याणि यानि मे यानि चेह निषिद्धानि न व्रतं घ्नन्ति यानि तु। कश्यप उवाच न हिंस्याद्भूतजातानि न शपेन्नानृतं वदेत् न छिन्द्यान्न खरोमाणि न स्पृशेद्यमङ्गलं नाप्सु स्नायान्न कुप्येत न सम्भाषेत दुर्जनैः न वशिता धौतवासः सृजं च विद्रतां क्वचित् नोच्छिष्टं चण्डिकान्नं च सामिषं रसलाहृतं भुञ्जीतोदक्यया दृष्टं पिबेदञ्जलिना त्वपः नोच्छिष्टा स्पृष्टसलिला सन्ध्यायां मुक्तमूर्धजा अनर्चितसंयतबाड्ना संवीता बहिश्चरेद् नाधौतपादा प्रयता नार्द्रपान्नो उदक्षिराः शयितनापरान्नान्यैर्नग्ना न च सन्ध्ययोः द्यौतवासाः शुचिर्नित्यं सर्वमङ्गलसंयुता पूजयेत् प्रातराशात् प्रागो विप्रान् श्रियमच्युत स्त्रियो वीरवतीश्चार्चेत गन्धबलिमण्डनैः पतिं चार्च्योपतिष्ठेत ध्यायेत् कोष्ठगतं च तं संवत्सरं पुंसवनं व्रतमेदत् विप्लुतं धारयिष्यसि चेत्तोभ्यं सकृहा भविता श्रुतः बाणमित्यभिप्रेत्याथ दितिराजन्महामनाः काश्यपं गर्भमाधत्त व्रतं चाञ्जो दधारसा मातृश्वशुरभिप्रायम् इन्द्र आज्ञायमानद शुश्रूषेणाश्रमस्थां दितिं पर्यचरत् कविः नित्यं वनात् सुमनसः फलमूलसमित्कुशान् पत्राङ्कुरमृदोपश्च काले काल उपाहरत् एवं तस्या व्रतस्थाया व्रतच्छिद्रं हरिर्नृप प्रेप्सुः पर्यचरन् जिह्मो मृगहेव मृगाकृतिः नाध्यगच्छद् व्रतच्छिद्रं तत्परोऽथ महीपते चिन्तां तीव्रां गतः शक्रः केन मे स्याच्छिवं त्विह एकदा सा तु सन्ध्यायाम् उच्छिष्टा व्रतकर्षिता अस्पृष्टवार्यधौताङ्घ्रिः शुश्वापविधिमोहिता लब्ध्वा तदन्तरं शक्रो निद्रापहरतचेतसः दितेः प्रविष्ट उदरं योगेशो योगमायया चकर्त सप्तधा गर्भं वज्रेण कनकप्रभं रुदन्तं सप्तधैकैकं मारोदीरितान् पुनः ते तमूचुः पाट्यमानाः सर्वे प्राञ्जलयो नृप नो जिघांससि किमिन्द्र भ्रातरो मरुतस्तव मा भैष्टभ्रातरो मह्यं यूयमित्याह कौशिकः अनन्यभावान् पार्षदान् आत्मनो मरुतां गणन् न ममार्दितेर्गर्भः श्रीनिवासानुकम्पया बहुधा कुलचक्षुन्नो द्रोण्यस्त्रेण यथा भवान् सकृद्दृष्ट्वादिपुरुषं पुरुषो याति साम्यतां
संवत्सरं किञ्चिदूनं दित्या यद्धरिरर्चितः षड्रुरिन्द्रेण 50 देवास्ते मरुतो भवन् व्यपोह्य मातृदोषं ते हरिणा सोमपाः कृताः दितिरुत्थाय ददृशे कुमारान् नलप्रभान् इन्द्रेण सहितान् देवी पर्यतुष्यदनिन्दिता अथेन्द्रमाहताताहमा आदित्यानां भयावहम् अपत्यमिच्छन्त्यचरं व्रतमेतत् सुदुष्करम् एकः सङ्कल्पितः पुत्रः सप्ताभवन् कथं यदि ते विदितं पुत्र सत्यं कथय मामृषा। इंद्र उवाच अम्ब तेऽहं व्यवसितम् उपधार्या गतोऽन्तिकं लब्धान्तरोच्छिदं गर्भम् अर्थबुद्धिर्न धर्मवित् क्रतो मे सप्तधा गर्भ आसन् सप्तकुमारकाः तेऽपि चैकैकशो व्रक्णाः सप्तधा नापिताम्रिरे मम्रिरे ततस्तत्परमाश्चर्यं वीक्ष्याध्यवसितं मया महापुरुषपूजायाः सिद्धिकाप्यनुषङ्गिणी आराधनं भगवत इहिमाना निराशिषः ये तु नेच्छन्त्यपि परं ते स्वार्थकुशलाः स्मृताः आराध्यात्मप्रदं देवं स्वात्मानं जगदीश्वरं को वृणीते गुणस्पर्शं बुधा स्यान्नरकेऽपि यत् तदिदं मम दौर्जन्यं बालसस्य महीयसी क्षन्तुमर्हसि मातस्त्वं दिष्टया गर्भो मृतोत्थितः। श्री शुक उवाच इन्द्रस्तयाभ्यनुज्ञातः शुद्धभावेन तुष्टया मरुद्भिः सह त्वां नत्वा जगाम त्रिदिवं प्रभुः एवं ते सर्वमाख्यातं यन्मां त्वं परिपृच्छसि मङ्गलं मरुतां जन्म किं भूयः कथयामि ते। ओ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठ स्कन्धे मरुदुत्पत्ति कथनं नाम अष्टादशोः अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ एकोनविंशो अध्यायः। श्रीराजोवाच व्रतं पुंसवनं ब्रह्मन् भवता यदुदीरितं तस्य वेदितुमिच्छामि येन विष्णुः प्रसीदति। श्रीशुकोवाच शुक्ले मार्गशिरे पक्षे यो सिद्धर्तुरनुज्ञया आरभेत व्रतमिदं सार्वकामिकमादितः निशम्य मरुतां जन्म ब्राह्मणाननुमन्त्र्य च स्नात्वा शुक्लदति शुक्ले वसितालङ्कृताम्बरे पूजयेत प्रातराशात् प्राग्भगवन्तं श्रियासः अलं ते निरपेक्षाय पूर्णकाम नमोऽस्तु ते महाविभूतिपतये नमः सकलसिद्धये यथा त्वं कृपया भूत्या तैजसा महिनौजसा जुष्ट ईश गुणैः सर्वैः ततोऽसि भगवान् प्रभुः विष्णुपत्नी महामाये महापुरुषलक्षणे प्रियेथा मे महाभागे लोकमार्त नमोऽस्तु ते। ओम नमो भगवते महापुरुषाय महानुभावाय महाविभूतिपतये सह महाविभूतिभिर्बलिम् उपहराणीति अनेना हर हर मंत्रेण विष्णुरावाहनार्घ्य पाद्योपस्पर्शनस् स्नानवास उपवीत विभूषण गंधपुष्प धूप दीपोपहाराद्युपहाराश्च समाहित उपाहरेत हविः शेषं तु जुहुवाद अनले द्वादशाहुतेः।
ॐ नमो भगवते महापुरुषाय महाविभूतिपतये स्वाहेति श्रियं विष्णुं च वरदाव आशिषां प्रभवाबुभौ भक्त्या सम्पूजयेन्नित्यं यदि चेत् सर्वसम्पदः प्रणमे दण्डवद् भूमौ भक्तिप्रहुवेण चेतसा दशवारं जपेन्मन्त्रं ततः स्तोत्रमुदीरयेत् युवां तु विश्वस्य विभु जगतः कारणं परम् इयं हि प्रकृतिः सूक्ष्मा मायाशक्तिर्दुरतया तस्या अधीश्वरः साक्षात् त्वमेव पुरुषः परः त्वं सर्वयज्ञैर्ज्ञेयं क्रियेयं फलभुग् भवान् गुणव्यक्तिरियं देवी व्यञ्जको गुणभुग् भवान् त्वं हि सर्वशरीरात्मा श्रीः सरेन्द्रियाश्रया नामरूपे भगवती प्रत्ययस्त्वं पाश्रयः यथा युवां त्रिलोकस्य वरदौ परमेष्ठिनौ तथा मा उत्तम श्लोक सन्तु सत्या महाशिषः इत्यभिष्टूय वरदं श्रीनिवासं श्रियासः तन्निःसार्योपहरणं दत्त्वा च मन अर्चयेत् ततः स्तुवीत श्रोत्रेण भक्तिप्रहुवेण चेतसा यज्ञोच्छिष्टं वग्राय पुनरभ्यर्चयेद्धरिं पतिं च परया भक्त्या महापुरुषचेतसा प्रियस्तैस्तैरुपमने नमेत प्रेमशीलः स्वयं पतिः बिभ्रयात् सर्वकर्माणि पत्न्या उच्चावचीनि च कृतमेकतरेणापि दम्पत्योरुभयोरपि पत्न्यां कुर्यादनर्ह्यायां पतिरेतत् समाहिता विष्णोर्व्रतमिदं बिभ्रन् न विह्नयात् कथञ्चन विप्रान् स्त्रियो वीरवतीः सद्गन्धबलिमण्डनैः अर्चेद हर भक्त्या देवं नियमास्थितः उद्धास्य देवं स्वे धाम्नि तन्निवेदितमग्रतः अध्यात्मविशुद्ध्यर्थं सर्वकामर्धये तथा एतेन पूजाविधिना मासान् 12 हयनं नीत्वाथोपचरेत् साध्वी कार्तिके चरमे हनि शोभूतेप उपस्पृश्य कृष्ण अभ्यर्चये पूर्ववत् पयः श्रुतेन जुहुयाच्च चरुणा सह सर्पिषा पाकयज्ञविधानेन 12 पतिः आशिषः शिरसादाय द्विजैः प्रीतैः समीरिताः प्रणम्य शिरसा भक्त्या भुञ्जीत तदनुज्ञया आचार्यमग्रतः कृत्वा वाग्यतः सह बन्धुभिः दद्यात् पत्न्यै चरोः शेषं सुप्रजस्त्वं सुसौभगम् एतच्चरित्वा विधिवत् व्रतं विभोरभीप्सितार्थं लभते पुमानिः स्त्रीत्वे ददास्थाय लभेत सौभगं श्रियं प्रजां जीवपतिं यशोगृहं कन्या च विन्देत समग्रलक्षणं त्वं वीराहत किल्बिषागतिं मृतप्रजा जीवसुता धनेश्वरी सुदुर्भगा सुभगा रूपमग्रयं विन्देद विरूपा विरजा विमुच्यते या आमया वीन्द्रियकल्पदेहम् एतत् पठन् अभ्युदये च कर्मण् ह्यनन्ततृप्तिः पितृदेवतानं तुष्टाः प्रयच्छन्ति समस्तकामान्
होम वसाने हुत भुक श्री हरिश्च राजन् महन् मरुतां जन्म पुण्यं दितेर्व्रतं चाभिहितं महत्ते। इति श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसहस्रयां पारमहंस्यां संहितायां षष्ठस्कन्धे पुंसवनव्रतकथनं नाम एकोनविंशोः अध्यायः। इति षष्ठः स्कन्धः सम्पूर्णम्। हरि ओम तत्सत्। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविंदम तुभ्यमेव समर्पयेत्। छठवां अध्याय स्कंध पूरा हो चुका है।